वरुणस्ते कृणोतु जयन्तं त्वानुदेवां मदयन्तो देनाम्। ॐ जथेन्द्रस्य इन्द्राणी यथा रामदेवस्य सीतया यथा रावणस्य मन्दोदरीं यथा शन्तनुर्गङ्गा यथा नलस्य दमयन्ति यथा पुरुरवशोर्वशि यथा विष्णुरुक्मिणी यथा उमा पशुपतिरेवं तुभ्यं मयम्। अनेन वटुमन्त्रस्य ब्रह्मारुषि देवी गायत्री छन्दसि वटुर्वामनुदेवताः वटो परिग्रहणे विनियोगः। त्वं मर्कस्तं यथा सोमं त्वं रुद्रं प्रजापति त्वमेव विष्णुपरमात्मा च वटुदेव इति स्मृतः। अतसि कुसुमं श्यामं पद्माख्यं पीतवाससं कदम्ब मालिनं कृष्णं ध्यायतं नास्ति। কোর কৃপয়া ভব সাগর পারম গঙ্গায় সমুখায় ত্রিপাদদর্শিন্যে নমঃ। ध्याय ध्यानमन्त्रपदपुष्पाञ्जलिं समर्पयामि। मनेनं तज्जलं पूजास्य सपर्यन्तमन्यपात्रे किञ्चित् रक्षणीयम्। आसादिपात्रेषु सम्पृक्ष्येदम् अपवित्रो पवित्रो वां सर्वावस्थां गतोऽपि वां यास्मै पुण्डरीकाख्यं समाय यन्तरशुचि आपो इष्टमयो भूपास्तानौर्ज ददातनुं मयेरुणाय चक्षसे योऽवसीपतमरसं तस्य वायते नमोऽसतेरेव मातरम्। तस्मा अरङ्गमावयो यस्य क्रियाय जिन्मथ आपो जनयथा जनाम्। ॐ मद्यो शान्ति अन्तरिक्ष शान्ति वनस्पतय शान्ति आप शान्ति तेजा शान्ति पृथिवी शान्ति विश्वे देवा शान्ति ब्रह्म शान्ति सर्वं शान्ति शान्तिरेव सामां शान्तिरेधि। ॐ मणिनां ॐ आत्मतत्त्वाय स्वां विद्यातत्त्वाय स्वां शिवतत्त्वाय स्वाहा इति राजम्यं कुर्यादस्तिजलं प्रख्यालयम्। अनेन चन्दनस्य महापुण्यं पवित्रं पापनाशनं मापदाहरते।